अथ दशमोऽध्यायः। श्रीकृष्ण का द्वारकागमन। शौनक उवाच हत्वा स्वरिक्तस्पृद आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजे प्रत्यवरुद्ध भोजनः कथं प्रवृत्त किमकारशित्ततः। सूत उवाच वंशं कुरुर्वंशदवाग्निहत्तं संग्रोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तम् प्रवृत्त विज्ञान विदूत विभ्रमः सशास गामिन्द्र इवाजिताश्रय परिद्युपान्तामनुजानुवर्तितः। कामं बवर्ष परजन्य सर्वकामदुगामहि सचशोस्मा व्रजान् गाव पयसोदस्वितुर्मुदा नद्य समुद्रा गिरय सवनस्पतिविहृदः फलन्त्योषधय सर्वा कामवृत्तन्तु तस्य वै नाधयो व्याधय क्लेशा दैवभूतात्महेतवः। अजातशत्रवा भवन् जन्तूनां राज्ञकर्हिचित् उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञात परिष्वज्याभिवाद्यतम् आरुरोह कथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं शाङ्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनम् तस्मिन् यस्तदया पार्थ सहेरन् विरहं कथम् दर्शन स्पर्शन संलाप शयानासन भोजनैः सर्वे ते निमिषैरक्षे तमनुद्रुतचेतसः वीक्षन्त स्नेह सम्बन्धा विचेलुस्तत्र तत्रः न्यरुन्नन्दुद्गलद्बाष्प मोत्कण्ठ्या देवके सुते निर्यात्यागारान्नो भद्रम् इति स्याद्वान्धवस्त्रियः मृदङ्गशङ्खभैर्यश्च वीणाप्रणवगो मुखाः धुन्दुरयानकघण्टाद्या नेदुर्दुन्दुभयस्तथा प्रसादशिखरारूढा कुरुनार्योदिदृक्षया वव्यसो कुसुमे कृष्णम् प्रेम व्रीडास्मिते क्षणाः सितात्पत्रम् जग्राह मुक्ता दाम विभूषितम् रत्नदण्डम् गुडाकेश प्रिय प्रियतमस्यः उद्धव सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाण कुसुमै रेजे मधुपते पथे अस्रोयन्ताशिष सत्या तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासे सञ्जल्प उत्तमश्लोकचेतसाम् कौरवेन्द्रपुरस्त्रीणाम् सर्वश्रुतिमनोहरः स वै किलायम् पुरुषा पुरातनो य एक आसेद्विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्यसि सुप्तशक्तिषु स एव भूयो निजवेद्य चोदिताम् स्वजीव मायाम् प्रकृतिम् सृक्षितिम् अनामरूपात्मनिरूपनामने विदत्समानो नुससार शास्त्रकृत् स वा अयम् यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिष्वनः पश्यन्ति भक्त्युक्कलितात्मनात्मना नन्वेष सत्त्वम् परिमाष्टुमर्हते स वा अयम् सख्यनुगेत सत्कथो वेदेषु गुह्येषु च गुह्यवादिवे य एक ईशो जगदात्मलीलया सृजत्यवत्यति न तत्र सज्जते यदा यधर्मेण तमोधयो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगम् सत्यमृतम् दयाम् यशो भवाय रूपाणि ददद्युगे युगे अहो अलम् श्लाघ्यतमम् यदोकुल महो अलम् पुण्यतमम् मधुर्वनम् यदेश पुंसाम् वृषभश्रियपते स्वजन्मना चक्रक्रमेण चाञ्चते अहो बत स्वर्यशस्त्रकरे कुशस्थले पुण्ययशस्करे भुव पश्यन्ति नित्यम् यदनुग्रहे स्थितम् स्मितावलोकम् स्वपितिम् स्मयत्प्रज्ञा नूनम् वृतस्नानहुता दिनेश्वर समर्चितो यस्य गृहेत पाणिभिः पिबन्ति या सख्यधरामृतम् मुहुः व्रजस्त्रिया सम्मुहुर्दाशया या वेद्यशुल्केन हृता स्वयंवरे
प्रमथ्य चेद्य प्रमुखान् हि शुष्मिणः प्रद्युम्न साम्बाम्बसुतादयो परा याश्चाहृता भौमवधे सहस्रशः एता परं स्त्रीत्वमपास्तपेशलम् निरस्तशौचम् वत साधु कुर्वते यासाम् गृहात् पुष्करलोचनपते न जात्वपेत्या हृतिभिर्हृदि स्पृशन् एवं विदा गदन्तेनाम् सगिरा पुरयोषिताम् निरीक्षणेनाभिनन्दन् सस्मित्तेन ययौ हरिः अजातशत्रुपृतनाम् गोपेथाय मदुप्दुषः परेभ्यः शङ्किता स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् शौरे कौरवान् विरहातुरान् सन्निवर्त्य दृढम् स्निग्धान् प्राह्यास्वनगरीम् प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सुयामुनान् ब्रह्मावर्तम् कुरुक्षेत्रम् मत्स्यान् सारस्वतान्नथ मरुद्धन्वमतिक्रम्य सौवीराभीरयोपरान् आनर्तान् भार्गवोपागात् शान्ताबाहो मनाग्विभुः तत्र तत्र हतत्रत्यै हरे प्रत्युद्यतार्हणः सायं भेजेद् सम्प्रश्चात् गविष्टो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकागमनं नाम 10मो अध्यायः। अथ 11 अध्यायः। द्वारका में श्री कृष्ण का राजोचित स्वागत। सूत उवाच आनर्तान् स उपव्रज्य स्ववृद्ध्याञ्जनपदान् स्वकान् दद्मोदरवरम् तेषाम् विषादम् शमयन्निव स उच्चकाशे धवलोदरोदरो प्युरुक्रमस्याद्धरशोणशोणिमा दाद्मायमान करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः तमुपसृत्य निनदम् जगद्भयभयावहम् प्रत्युद्गयो प्रजा सर्वा भर्त्रे दर्शनलालसाः तत्रोपनेतबलयो रविर्दीपमिवादृताः आत्मा रामम् पूर्णकामम् निजलाभेन नित्यदा प्रत्युदफुल्लमुखा प्रोचुर् हर्षगद्गदया गिरा पितरम् सर्वसुहृदम् अवितारमिवार्भकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजम् विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् परायणम् क्षेममिहेच्छताम् परम् न यत्र कालः प्रभवेत् परः प्रभो भवाय नस्त्वम् भव विश्वभावना त्वमेव माता तसुहृत्पते पिता त्वम् सद्गुरुर्न परमम् च दैवतम् यस्यानुवृत्त्या कृतिनो बभूविमा अहो सनाथा भवता स्म यद्वयम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपम् तव सर्वसौभगम् यरहम् भुजाक्षापससारभो भवान् कुरुन्मधुनुवात सुहृद्दृक्षया तत्राब्दकोटे प्रतिमक्षणो भवेत् रविम् विनाक्ष्णोरिवर्णस्तु वाचा इति चोदरिता वाचा प्रजानाम् भक्तवत्सलः शृण्वानोऽनुग्रहम् दृष्ट्या वितन्वन् प्राविशत्पुरीम् मदभोजदशार्हार्ह कुकुरान्धकृष्णिभिः आत्मतुल्यबलैर्गुप्ताम् नागैर्भोगवतीमिव सर्वतो सर्वविभव पुण्यवृक्षलताश्रमै उद्यानोपवनारामै वृत्तपद्माकरस्त्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणम् चित्रध्वजपताकाग्रे रन्ता प्रतिहता तताम् सम्मार्जितमहामार्ग रथ्यापणकचत्वराम् सिक्ताम् गन्धजलैरोक्ताम् फलपुष्पाक्षताङ्कुरैः द्वारे द्वारे गृहाणाम् च दध्यक्षतफलेक्षुभिः अलङ्कृताम् पूर्णकुम्भे बलिभिर्धूपदीपकैः निशम्या प्रेष्ठमायान्तम् वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवते सुतः प्रहर्षवेगोच्छसित शयनासनभोजनाः वारणेन्द्रम् पुरस्कृत्य ब्रह्मणे ससुमुलुङ्गले शङ्खतुर्यनिनादेन ब्रह्मघोषेण चादृता प्रत्युज्जग्मुरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानिस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात
कपोलवदनस्त्रियः नटनर्तकगन्धर्वाः सूतमागद्धवन्दिनः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवांस्तत्र बन्धूनाम् पौराणामनुवर्तिनाम् यथा विद्युपसङ्गम्य सर्वेषाम् मानमादधे प्रव्वाभिवादनाश्लेष करस्पर्शस्मृतिक्षणैः आश्वास्य चाश्वपाकेभ्यो वरश्चाभिमतिर्विभुः स्वयं च गुरुभिर्विप्रे सदारिस्थभिरैरपि आशीभिर्युज्यमानोऽन्ये वन्दिभिश्च विशत्पुरम् राजमार्गम् गते कृष्णे द्वारकायाकुलस्त्रियः हर्म्याल्न्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यम् निरीक्षमाणानाम् यदपि द्वारकौकसाम् नैव तृप्यन्ते हीदृश श्रियो धामाङ्गमच्युतम्